प्रियंसः छात्रा अद्य प्रौढमनोरमा ग्रन्थस्य तृतीयः पाठः प्रारभ्यते। द्वितीयपाठे भवन्तः श्रुतवन्तः यत् माहेश्वर सूत्रेषु यत् अन्तिमं हल सूत्रं वर्तते तत्र हकारग्रहणस्य प्रयोजनमासीत् वल् रल् झल् शल् एतेषु चतुर्षु प्रत्याहारेषु हकारस्य ग्रहणम्। यदि एतेषु चतुर्षु प्रत्याहारेषु हकारस्य ग्रहणं न स्यात् तदा आपत्तिः स्यात्। एकैकस्य आपत्तेः उदाहरणमपि ग्रन्थकारेण प्रस्तुतं। तत्र वल् इत्यस्य उदाहरणं रुधिः स्वपिः इत्यत्र बलादिलक्षण इट् यः भवति रुदादिभ्यः सार्वधातुके इति सूत्रेण हकारे परे तस्मिन् बलादित्वाभावात् भवितुं नार्हति। अतः बल प्रत्याहारी हकारस्य पाठः आवश्यकः। ऐसे तरह एवमेव यथा रलो विबुधात् धलादि संश्च इति सूत्रेण स्नेहधातु हकारस्य रलन्तत्वात् रल प्रत्याहारी हकारस्य पाठत्वात् तदुत्तरवर्तिनः क्त्वा प्रत्ययस्य विकल्पेन कित् भवति। तेन यदा कित् भवति तदा गुणस्य निषेधो भवति। तेन स्नेहित्वा इति रूपं भवति। यदा च कित् न भवति तदा पुगन्तलघुपदस्य च इति सूत्रेण गुणो भवति स्नेहित्वा भवति। एवमेव तत्र झल् इत्यस्य उदाहरणम् अदाग्धाम् इति दत्तं। यदा दः धातुः लुङ् लकारे प्रथम पुरुषस्य द्विवचने तस् क्रियते, चिले लुङ् चिले सिच् क्रियते, लुङ् लङ् षडुदात्तः लुङ् लङ् लङ् षडुदात्तः इति सूत्रेण अडागमः क्रियते। तदा अदः स तस् तस् इत्यस्य स्थाने ताम् आदेशः भवति। इदानीं यत् हकारः वर्तते स झल् प्रत्याहारे आगच्छति। तेन च अत्र झलो झलि इति सूत्रेण सिचः लोपो भवति। यदि हकारस्य झल् प्रत्याहारे पाठः न स्यात् तदा सिचः लोपाभावे अदग्धाम् इति यद्रूपं भवति तद्भवितुं नार्हति। अतः झल् प्रत्याहारे हकारस्य ग्रहणार्थं हल् इति चतुर्दश सूत्रे हकारस्य ग्रहणम् आवश्यकम्। अन्ते च तत्र उक्तं शल् प्रत्याहारेषु हकारस्य पाठः भवेत्। एतदर्थं हल् सूत्रे हकारस्य ग्रहणम् आवश्यकम्। उदाहरणं तत्र दत्तम् अस्ति यत् अलिक्षत् इति। तत्र लिह धातुः अस्ति लुङ् लकारे प्रथम पुरुषस्य एकवचने यदा तिप् प्रत्ययः आगच्छति चिले लुङ् चिले सिच् एवं च अडागमे कृते अलिह यदा सिच् प्राप्नोति तदा सिच् अत्र बाध्यते शल् युगुब्धादनिटक्स इति सूत्रेण। हकारे शलत्वम् अस्ति। शल् प्रत्याहारे हकारः आगच्छति। अतः शलन्तात् परस्य चिलि इत्यस्य स्थाने क्ष आदेशः भवति। तेन अलिक्षत् इति रूपं सिद्ध्यति। इत्थञ्च पूर्वस्मिन् पाठे अस्माभिः पठितम्। अद्य इदानीम् अस्मिन् पाठे हलन्त्यम् इति सूत्रस्य विषये चर्चा क्रियते।
एहि अद्य हलन्त्यम् इति सूत्रं वयं पठामः। भवन्तः सिद्धान्तकौमुद्यां हलन्त्यम् इति सूत्रद्वयं दृष्टं भवेत्, परञ्च भवता एतद् ध्यातव्यं यत् उभयोः अपि सूत्रयोः संख्या समाना अस्ति। अष्टाध्याय्याः प्रथम अध्यायस्य तृतीयपादस्य तृतीयं सूत्रं हलन्त्यमिति, परञ्च हलन्त्यम् इति सूत्रद्वयं सिद्धान्तकौमुद्यां दृश्यते, परञ्च अष्टाध्याय्यां हलन्त्यमिति एकमेव सूत्रम् अस्ति। इदानीं छात्रेषु जिज्ञासा भवति यत् एकस्यैव सूत्रस्य अर्थ वारद्वयं पाठः किमर्थं कृतः श्रीमता भट्टोजीदीक्षितेन इति, तत्र कः हेतुरिति विचारयन्तु। यत् प्रथमं सूत्रं हलन्त्यम् अस्ति तस्य सूत्रस्य अर्थः अस्ति उपदेशे अन्त्यं हलित् स्यादिति। अस्य सूत्रस्य अर्थ ज्ञानाय सूत्रे यावन्ति पदानि वर्तन्ते तेषां सर्वेषामपि पदानां यावत् अर्थबोधः न स्यात् तावत् सूत्रस्य अर्थबोधः भवितुं नार्हति, यतोहि न हि पदार्थज्ञानम् अन्तरेण वाक्यार्थज्ञानं सम्भवति। अतः सूत्रे उपात्तानां समेषां पदानाम् अर्थज्ञानम् अन्तरेण वाक्यार्थबोधः भवितुं नार्हति। अत्र उपदेश इति एकं पदं वर्तते। यद्यपि सूत्रे उपदेशपदं नास्ति, परञ्च एतस्मात् सूत्रात् पूर्वम् उपदेशे अजनुनासिक इति सूत्रं वर्तते। इत्संज्ञायाः तत् हि प्रथमं सूत्रम् अस्ति। तस्मात् सूत्रात् उपदेशे इति पदस्य इति पदस्य च अत्र अनुवृत्ति भवति। तेन उपदेशे अन्त्यं हल् इति स्यात् इति सूत्रार्थो भवति। उपदेश आद्योच्चारणमिति तत्रैव लिखितम् अस्ति। उपदेश आद्योच्चारणमिति कथम उपदेश पदस्य आद्योच्चारणम् इत्यर्थः जातः। तत्र उप इति यद् अव्ययं तस्य आदिः अर्थः अस्ति। दिश धातुः उच्चारणार्थकः अस्ति। एवं च अत्र घञ् प्रत्ययः भावे अस्ति। अतः उपदेशनम् उपदेशः। अत्र उपदेशपदेन आद्योच्चारणम् अर्थात पाणिनि प्रवृत्तीनाम् आचार्याणां शास्त्र विषयकं यत् प्रथमम् उच्चारणं तत् उपदेशपदेन गृह्यते इति। अतएव अन्यत्र उपदेशं व्याख्याता ग्रंथकारेण उक्तं धातु सूत्र गणोनादि वाक्यलिंगानुशासनम् आगम प्रत्ययादेशा उपदेशाः प्रकीर्तिताः इति। धातु सूत्र गण उणाद वाक्य लिंगानुशासनम् आगम प्रत्यय आदेशाः एते उपदेशपदेन व्यपदिश्यन्ते इति। यद्यपि अग्रे चर्चा भविष्यति अस्याः कारिकायाः व्याख्यानावसरे, परञ्च इदानीम् अस्माभिः सामान्यतया ज्ञेयं यत् यन्माहेश्वराणि सूत्राणि वर्तन्ते तानि सर्वाणि अपि उपदेशपदबोध्यानि वर्तन्ते। धातुः अपि उपदेशपदबोध्यः अस्ति, सूत्राणि अपि उपदेशपदबोध्यानि वर्तन्ते। अतः मन्ये एतेषु माहेश्वर सूत्रेषु यत् अन्त्यं हल्, अत्र हल् पदेन किं ग्राह्यम् इति जिज्ञासा भवति। यदि हल् पदेन प्रत्याहारः गृह्यते चेत् तदा सन्देहः भवति यत् प्रत्याहारस्य ज्ञानं कुतः स्यात्। यतोहि प्रत्याहारस्य ज्ञानं तु आदिरन्तेन सहेता इति सूत्रेण भवति।
आदिरन्तेन सहेता इति सूत्रेण प्रत्याहारस्य ज्ञानं तावत् भवितुं नार्हति यावच्च तस्मिन् सूत्रे इत पदेन ज्ञेयः यः अर्थः स ज्ञातव्यः स्यात्। अर्थात इत पदार्थ ज्ञानम अंतरेण प्रत्याहाराणां ज्ञानं भवितुं नार्हति यतोहि आदिरन्तेन सहेता इति सूत्रस्य अर्थः अस्ति अन्त्ये नेता सहित आदिर्मध्यगानां स्वस्य च संज्ञा भवति। अर्थात अन्त्ये विद्यमानं यत् इत्संज्ञकं पदं तेन सह आदि मध्यवर्तिनः च वर्णाः प्रत्याहारपदेन बोध्यन्ते इति। अत्र इत या पदस्य ज्ञानं हलन्त्यमिति सूत्राधीनं हल प्रत्याहारस्य ज्ञानम् आदिरन्तेन इति सूत्राधीनम्। अतः उभयम् अपि सूत्रम् उभयस्मिन् आश्रितं वर्तते। अन्यत् सूत्रम् अन्यस्मिन् आश्रितं वर्तते इत्यन्योन्याश्रयः भवति। अन्योन्याश्रयः शास्त्रे दोषाय कल्प्यते इति। अतः तद् उद्धरार्थम् एकस्यैव हलन्त्यम् इति सूत्रस्य आवृत्तिः कृता अस्ति। तदा द्वितीयस्य हलन्त्यम् इति सूत्रस्य अर्थः भवति हल इति सूत्रे अन्त्यम् इति स्यात्। अर्थात हल इति यत् चतुर्दशं सूत्रं तस्य यः अन्तिमः वर्णः लकारः स इति संज्ञकः अस्ति। इत्थञ्च अनेन हलन्त्यम् इति सूत्रेण इत पदार्थस्य ज्ञानं जातं। यत् चतुर्दश सूत्रस्थम् अन्त्यस्थं यत् किमपि तत् इत् संज्ञकं भवति। अर्थात लकारः इत् संज्ञकः अस्ति। इत् पदार्थस्य ज्ञाने जाते आदिरन्त्येन सहेता इति सूत्रेण अन्त्यो यो इत् संज्ञकः ल तेन सह आदि ह हकारादारभ्य लान्तं यावद्ये व्यञ्जनवर्णाः ते सर्वेपि हल प्रत्याहार शब्देन व्यपदिश्यते। अतः अत्र हल इति सूत्रस्य हलन्त्यम् इति सूत्रस्य आवृत्तिः कृता वर्तते। अतएव प्रौढमनोरमायाः मूले तत्र लिखितं सूत्रे अन्त्यमिति स्यात्। सूत्रे नाम हल इति सूत्रे अन्त्यमिति स्यात्। हल यत् चतुर्दशं सूत्रं तस्य अन्त्ये विद्यमानं यत् तत् इति संज्ञकं भवति इति सूत्रार्थः। इदानीं विचारः क्रियते यत् हलन्त्यम् अत्र कः समासः। तदा समाधानं दीयते अत्र सप्तमी तत्पुरुषः समासः अस्ति। हलि अन्त्यम हलन्त्यम। हलि अर्थात हल सूत्रे यत् अन्त्यम अन्त्ये विद्यमानं तत् इत् भवति। अतः सप्तमी तत्पुरुषः अत्र समासः अस्ति। अत्र जिज्ञासा क्रियते सप्तमी तत्पुरुषः समासः केन सूत्रेण भवितुम् अर्हति। यतोहि सप्तमी सौण्डः इति सूत्रम् अस्ति। तत्र सप्तम्यन्तस्य पदस्य सौण्डादिगण पठितैः शब्दैः सह समासो भवति। अन्त्यम् इति पदं सौण्डादिगणे पठितं नास्ति। तदा अन्त्यशब्दस्य सौण्डादिगणे पठितत्वाभावात् कथं सप्तमी सौण्डैः इति सूत्रेण समासः भवितुमर्हति। तदा समाधानं दीयते यत् सप्तमी सौण्डैः इति सूत्रस्य योग विभागः क्रियते। तेन योग विभागे कृते अर्थः भवति यत् सप्तम्यन्तं पदं सुबन्तेन सह समस्यते।
तो सुबंतम किमपि पदम भवितुमर्हति, तो अंत्यम यत् पदम तदपि सुबंतम, अतः तेन समासः भवति। तदेव प्रौढमनोरमाया मूले लिखितमस्ति, हलि अंत्यम इति विग्रहे सप्तमी इति योग विभागात् समासः। तत्र द्वितीयः अपि प्रकल्पः अस्ति, अथवा सुप सुपा इति वा समासः। सः सुपा इति सूत्रेण सुबन्तस्य सुबन्तेन सह समासः स्यात् इत्यर्थकेन सूत्रेण सह सपा सूत्रेण समासः भविष्यति। तो हलिति सुबन्तं पदम, अन्त्यम इत्यपि सुबन्तं पदम, अतः द्वयोः सुबन्तपदयोः समासः स्यात्, तदा हलन्त्यम इत्यपि भवितुमर्हति इति द्वितीयं समाधानम् अस्ति। तदा समाधानं पुनः क्रियते, अथवा एवं कर्तुं शक्यते, हल हस्य ल इति षष्ठी तत्पुरुषः समासः अपि कर्तुं शक्यते। हस्य ल तदा यद्वा षष्ठी तत्पुरुषोऽयं, हस्ति तत्पुरुषोऽयं, अर्थात षष्ठी तत्पुरुषः यदि क्रियते चेत् तदा हलः अन्त्यम हलन्त्यम, हल इति हल सूत्रम, तस्य अन्त्यो यो वर्णः तस्य संज्ञा इत्यपि भवितुम् अर्हति इति तत्र लिखितम् अस्ति, स्यादेतत्। अस्तु, अहं स्वीकरोमि। इदानीं विचारः क्रियते यत् हलन्त्यम् इति सूत्रस्य आवृत्तेः अपेक्षया हल इति एकदेशस्यैव कथं न तन्त्रम् आवृत्तिः एकशेषः वा क्रियते। यतोहि समग्रस्य सूत्रस्य आवृत्तेः अपेक्षया हल पदं द्वयम् अपेक्षितम् आसीत्। यतोहि एकेन हल पदेन चतुर्दशं सूत्रम्, अद्वितीयेन हल पदेन हल प्रत्याहारः, अतः समग्रस्य हलन्त्यम् इति सूत्रस्य आवृत्त्यपेक्षया हल इति एकदेशस्यैव तंत्र एक आवृत्ति एकशेषः अन्यतमेषु कश्चन भवेदिति तदेव प्रौढमनोरमायाः मूले लिखितमस्ति, स्यादेतत् हलित्येकदेशस्यैव तन्त्रावृत्त्येकशेष अन्यतमम् अस्तु। इदानीं विचारः क्रियते यत् तन्त्रं किन्नाम तन्त्रं, तदा तन्त्रस्य लक्षणम् अस्ति सकृत् उच्चरितत्वे सत्यनेकार्थबोधकत्वं तन्त्रत्वम्। अर्थात कस्यचिदपि पदस्य एकधा उच्चारणेन अनेके अर्थाः बुध्यन्ते इति तन्त्रत्वम्। तदा हल इति एकेनैव पदेन हल इति चतुर्दशं सूत्रम् हल इति प्रत्याहारः उभयस्यापि बोधः भवेत् इति तन्त्रम्। आवृत्तिस्तु भवता ज्ञायते एव, एकस्य पदस्य पुनः उच्चारणम् आवृत्ति उच्यते। तन्त्रं वा भवेत् येन एकेन हल पदेन चतुर्दशं सूत्रं हल प्रत्याहारश्च अस्माभिः ज्ञायेत, अथवा हल इति पदस्य आवृत्ति स्यात् एकेन पदेन चतुर्दशं सूत्रम् अद्वितीयेन हल इति प्रत्याहारः, अथवा एकशेषः स्यात्। तदा समाधान तदेव लिखितं यत् एषु त्रितयेषु कश्चन एकोपि उपायः कर्तुं शक्यते इति। अत्र जिज्ञासा विचारः क्रियते। हस्य ल यदा क्रियते हस्य ल तदा अर्थः भवति हस्य समीपे जो ल तस्य इति संज्ञा भवति। अत्र षष्ठी विभक्ते सामीप्यम अर्थम
भविष्यति इति व्याख्यानं करिष्यते। तदा लिखति हस्य ल इति व्याख्यास्यते। एवं विधं व्याख्यानं करिष्यामि। सामीप्यं षष्ठ्यर्थ षष्ठ्याः अर्थः सामीप्यं करिष्यते अथवा मास्तु तंत्रादि तंत्रम अपि न स्यात् समाहार द्वंद्व करिष्यते। हल च ल च इति हल वदति। समाहार द्वंद्व यदि करिष्यते तदा हल इति न तदा तो हल्ल इति भविष्यति। यतोहि हल च ल च अत्र कृते समाहार द्वंद्वे लकार द्वयं श्रूयेत। तदेव लिखितं समाहार द्वंद्वो हल च ल च इति वदति। लकार द्वयस्य या आपत्तिः भवद्भिः प्रदर्शिता तस्य समाधानम् अस्ति यत् संयोगान्तस्य लोपः इति सूत्रेण अन्त्यस्य एकस्य लकारस्य लोपः भविष्यति। तेन हल इति सूत्रं स्यादेव। मैवम् अत्र चर्चा क्रियते यत् भवता यावन्ति समाधानानि अत्र दत्तानि तत्सर्वम् अरुचिकरमेव। सर्वाण्यपि समाधानानि दोषावहान्येव सन्ति। कथमिति प्रश्ने आद्य समासस्य क्लिष्टत्वात्। आद्य यद्भवता हस्य ल इति उक्तम् एवं च सामीप्यं षष्ठ्या अर्थः भवद्भिर्प्रोक्तः तन्न भवितुमर्हति। षष्ठ्याः सामीप्यम् अर्थः क्वापि नोक्तं वर्तते। भवन्तः विचारयन्तु यदि षष्ठ्याः सामीप्यम् अर्थः स्यात् तदा ब्राह्मणस्य कम्बलः ब्राह्मणकम्बलः। अत्र ब्राह्मणस्य समीपे कम्बलः इत्यर्थस्य बोधः स्यात्। तदा तो ब्राह्मणस्य समीपे कस्यचित् अन्यदीयोऽपि कम्बलः ग्रहीतुं शक्यते। परञ्च तथा लोके अर्थबोधः न भवति। ब्राह्मण स्वामिकः कम्बलः इत्येव अर्थः तत्र बुध्यते। तदेव लिखितं न हि ब्राह्मण कम्बलः इत्यादौ ब्राह्मण समीपवर्त्यन्यदीयः कम्बलः प्रतीयते। लोके कदापि ब्राह्मण कम्बल इति पदेन ब्राह्मण समीपवर्ती अन्यदीयः कम्बलः इति न प्रतीयते। अतः सामीप्यं षष्ठ्याः अर्थः भवितुं नार्हति। न वा चित्रगु शब्दात् चित्रगवीनां समीपवर्ती वृक्षः वृक्षादिः प्रतीयते। चित्रगुः भवति तो चित्रा गावः यस्य असौ चित्रगुः चित्र गोस्वामी इति अर्थः बुध्यते। परञ्च यदि षष्ठ्याः सामीप्यम् अर्थः क्रियते तथा चित्र गो समीपवर्ती वृक्षादीनामपि प्रतीतिः भवितुमर्हति। एतञ्च ज्ञायते षष्ठ्याः सामीप्यम् अर्थः न भवति। अतएव अनन्तरादिषु न समासो अनभिधानात् इति स्पष्टं करे। अतएव भाष्ये सामीप्यर्थकः यः या विभक्ति षष्ठी तस्याः समासः क्वापि नोक्तः वर्तते। अतः यदि षष्ठी विभक्ति करिष्यते चेत् तदा तत्र समास एव भवितुं नार्हति। तदा ब्राह्मण कम्बलः नहीं ब्राह्मणस्य कम्बलः। परञ्च व्यस्त प्रयोगोऽपि भवितुं नार्हति। यतो हि व्यस्त प्रयोगेन यादृशस्य अर्थस्य प्रतीतिः अपेक्षते तादृशस्य अर्थस्य लाभः न स्यादिति। तदेव लिखितम् अस्ति किं बहुना ब्राह्मणस्य कम्बलः
चित्रागावो अस्य इति व्यस्त प्रयोगोपि तत्र अनिष्टः। यदि समासरहितस्य प्रयोगः कर्तुं शक्यते तदपि युक्तकरं नास्ति इति। द्वितीये संयोगान्तो लोप दुर्लभः। भवता उक्तं यत् संयोगान्तस्य लोपः इति सूत्रेण द्वितीयस्य लकारस्य लोपो भविष्यति। यदि समाहार द्वन्द्वः क्रियते चेत् हल् च ल च तदा हल् इति न अन्त्यो यो वर्णः लकारः तस्य संयोगान्तस्य लोपः इति सूत्रेण लोपः स्यात् तदपि युक्तकरं नास्ति। यतो हि यणः प्रतिषेधो वाच्यः इत्येकं वार्तिकं वर्तते। तेन वार्तिकेन अन्त्यस्य यणवर्णस्य लोपस्य निषेधः भवति। अतः अयं हि लकारः यणवर्णः अन्त्यो वर्णः तस्य तु लोपः न स्यात्। अत्र कस्य जिज्ञासते यत् यणः प्रतिषेधो वाच्यः इति वार्तिकस्य तु प्रत्याख्यानमेव जातं। तदा यदि वार्तिकस्य प्रत्याख्यानम् अस्ति तदा लोपः केन वार्यते इति। तदा समाधानं दीयते यणः प्रतिषेधो वाच्यः इति वार्तिकस्य समाधान तदा भवति यदा संयोगान्तस्य लोपः इति सूत्रे झलो झलि इति सूत्रात् झल इति पदस्य अनुवृत्तिर्भवति। तेन संयोगान्तस्य लोपः इति सूत्रस्य अर्थः भवति संयोगान्तं यत् पदं तदन्तस्य झलः लोपः। अत्र लकारः झल् प्रत्याहारे नागच्छति तेन लोप एव न स्यात्। अतः यण प्रतिषेधो वाच्यः इति वार्तिकस्य प्रत्याख्यान पक्षेपि संयोगान्तस्य लोपः इति सूत्रेण लकारस्य लोपः भवितुं नार्हति। मूल प्रौढमनोरमाया मूले अपि एतत् लिखितम् अस्ति। पश्यन्तु भवन्तः। द्वितीयेपि संयोगान्त लोपो दुर्लभः यणः प्रतिषेधारम्भात् तत्प्रत्याख्यान पक्षेपि झलो झलि इत्यतः झलग्रहणम् अपकृष्य झलो झलि इत्यस्मात् सूत्रात् झलग्रहणम् अपकृष्य संयोगान्तस्य झलो लोप विधानात् संयोगान्तस्य झल वर्णस्य लोपस्य विधानं क्रियते। अत्र लकारः झल वर्णे प्रत्याहारे नागच्छति अतः लोप एव न। किंच पदार्थबोधं विना वाक्यार्थबोधः संभवेन। मया पूर्वम् उक्तं यावत् पदानाम् अर्थबोधः न स्यात् तावत् वाक्यार्थबोधः न संभवति। अतः हलन्त्यम् इति सूत्रं यत् प्रथमम् आसीत् तस्मिन् सूत्रे हल इति पदस्य अर्थः किम् एतत् यावत् न ज्ञायेत तावत् सूत्रस्य वाक्यार्थबोधः भवितुं नार्हति। अतः इति हल पदार्थ सिद्धेः प्राक् यावत् हल पदार्थ हल प्रत्याहार एतस्य ज्ञानं न स्यात् सूत्रार्थावबोधे तदा सूत्रस्य अर्थबोधः न संभवति। एतत् प्रसक्ते तद् उद्धरार्थो अयं यत्नः। अतः तस्य उद्धरार्थम उद्धारकरणार्थम सूत्रस्य एकस्य हलन्त्यमित्यस्य आवृत्तिः अत्र कृता वर्तते। अस्यां च अवस्थायां हल शब्दार्थ अप्रसिद्धो द्वन्द्व एव दुर्लभः सह विवक्षाया असंभवात्। हल पदेन किं गृह्यते इति ज्ञानं नास्ति। तो समाहार द्वन्द्वोपि द्वन्द्व समासः तत्रैव भवति यदा उभयोः पदार्थयोः ज्ञानं स्यात् परस्परं पदार्थयोः अर्थस्य विवक्षा स्यात्। अतः सह विवक्षाया अभावात् द्वन्द्व समासः एव भवितुं नार्हति। इत्थञ्च भट्टो दीक्षिते मूले यत् कृतं हलन्त्यम् इति सूत्रस्य आवृत्तिरूपं कार्यं तत् समीचीनमेव अस्ति। अतएव लिखितं तस्मात् यथोक्तम् एव न्याय्यम्। अर्थात यत् मूले सिद्धांत कौमुद्यां लिखितं तद् न्यायं तद् उचितम् अस्ति। इत्थं
अद्य एषः पाठः पूर्णतां याति। पुनः अग्रिमे पाठे अग्रिमं सूत्रम् आदाय आगमिष्यामि। तावत् शुभमस्तु।